It's called Sri Radha Krupakataksha Stava Raja, the prayer for the merciful sidelong glance of Sri Radha. An appeal to Srimati Radharani from the Urdhvamanaya Tantra, spoken by Lord Shiva to Parvati. So it's the Sri Radha Krupakataksha Stava Stotram. मुनीन्द्र वृन्दवन्दिते त्रिलोकशोकहारिणि प्रसन्नवक्त्रपङ्कजे निकुञ्जभूविलासिनि व्रजेन्द्रभानुनन्दिनि व्रजेन्द्रसूनसङ्गते कदा करिष्यसि कृपाकटाक्षभाजनम् अशोकवृक्षवल्लरी वितानमण्डपस्थिते प्रवालवालपल्लव प्रवारुणाङ्घ्रिकोमले वराभयस्फुरत्करे प्रभूतसम्पदालये कदा करिष्यसि कृपाकटाक्षभाजनम् आनङ्गरङ्गमङ्गलप्रसङ्गभङ्गुरभ्रुवं सविभ्रमं ससम्भ्रमं दृगन्तबाणपातनै निरन्तरं वसीकृता प्रतीतिनन्दनन्दने कदा करिष्यसि कृपाकटाक्षभाजनम् तादित्सुवर्णचम्पका प्रदीप्त गौरविग्रहे मुखप्रभा परास्तकोटिसारदेन्दुमण्डले विचित्रचित्रसञ्चरच्चकोरसावलोचने कदा करिष्यसि कृपाकटाक्षभाजनम् मदोन्मदाति यौवने प्रमोदमानमण्डिते प्रियानुरागरञ्जिते कलाविलासपण्डिते अनन्यधन्यकुञ्जराज्यकामकेलिकोविदे कदा करिष्यसि कृपाकटाक्षभाजनम् अशेषहावभावधीरहीरहारभूषिते प्रभूतशातकुम्भकुम्भकुम्भिकुम्भसुस्तनि प्रशस्तमण्डहास्यचूर्णपूर्णसौख्यसागरे कदा करिष्यसि कृपाकटाक्षभाजनम् मृणालवालवल्लरी तरङ्गरङ्गदोर्लते लताग्रलास्य लोलनीललोचनावलोकने ललल्लुलन्मिलन्मनोज्ञमुग्धमोहनाश्रिते कदा करिष्यसि कृपाकटाक्षभाजनम् सुवर्णमल्लिकाञ्चित त्रिरेककम्बुकण्टके त्रिसूत्रमङ्गली गुणत्रिरत्नदीप्तिदीतिते सलोलनीलकुण्टल प्रसूनगुच्छगुम्फिते कदा करिष्यसि कृपाकटाक्षभाजनम् नितम्बबिम्बलम्बमानपुष्पमेकलागुणे प्रशस्तरत्नकिङ्किणी कलापमध्यमञ्जुले करीन्द्रशुण्डसण्डिके वरोहशोके कदा करिष्यसि कृपाकटाक्षभाजनम् अनेकमन्त्रनाडमञ्जुनूपुररवस्कलत् समाजराजहंसवंसनिक्वनाति गौरवे विलोलहेमवल्लरि विडम्बिचारुचङ्क्रमे कदा करिष्यसि कृपाकटाक्षभाजनम् अनन्तकोटिविष्णुलोकनम्रपद्मजार्चिते हिमाद्रिजा पुलोमजा विरञ्चजा वरप्रदे अपारसिद्धिरिद्धिदिग्धसत्पदाङ्गुलीनके कदा करिष्यसि कृपाकटाक्षभाजनम् महेश्वरी क्रियेश्वरी स्वदेश्वरी सुरेश्वरी त्रिवेदभारतीश्वरी प्रमाणशासनेश्वरी रमेश्वरी क्षमेश्वरी प्रमोदकाननेश्वरी व्रजेश्वरी व्रजाधिपे श्रीराधिके नमोऽस्तु ते।
इतीममद्भुतं स्तवं निशम्य भानुनन्दिनी करोतु सन्ततं जनं कृपाकटाक्षभाजनं भवेत् तदैव सञ्चितत्रिरूपकर्मनाशनं लभेत् तदा व्रजेन्द्रसूनुमण्डलप्रवेशनम् राकायां च सीतास्तं यां दशां यां च विशुद्धिः एकादश्यां त्रयोदश्यां यः पठेत् साधकसुधीः यं यं कामयते कामं तं तं नाप्ति साधकः राधा कृपा कटाक्षेन भक्ति स्यात् प्रेम लक्षणा ऊरुदग्ने नाभिदग्ने हृदग्ने कण्ठदग्नके राधाकुण्डजले स्थितः यः पठेत् साधकः सताम् तस्य सर्वार्थसिद्धिः स्यात् सामर्थ्यं तदा लभेत् ऐश्वर्यं च लभेत् साक्षात् तृषा पश्यति राधिकाम् तेन स तत्क्षणादेव तुष्टदत्ते महावरं येन पश्यति नेत्राभ्यां तत्प्रियं श्यामसुन्दरम् नित्यलीलप्रवेशं च ददाति श्रीव्रजाधिप अतः परतरं प्रार्थ्यं वैष्णवस्य न विद्यते इति श्रीमद्उद्वामये श्रीराधिकायै कृपाकटाक्षस्तोत्रं सम्पूर्णम् Hare Krishna. So prasadam is being served outside. If anyone wants, you can take. So we'll begin Vishnu Sahasranama Stotram for another 30 minutes now. Okay. ध्यानं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे सुगतातं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्माशेषेण पावनानि च सर्वशः युधिष्ठिरश्चान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कङ्कमर्चन्तः प्राप्नुयुर्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखादिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन नरः सदा परमं यो महत्तेजः परमं यो महत्तपः
परमं यो महद्ब्रह्म परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां यो व्ययप्रितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगाक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देव भगवान् देवकीसुतः अमृतांशोद्भवो बीजम् शक्तिर्देवकी नन्दन त्रिसामहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभविष्णुम् महेश्वरम् अनेकरूपदैत्यार्थम् नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुर्परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजम् देवकी नन्दन स्रष्टेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खभ्रूनन्दकी चक्रीति कीलकम् शाङ्गदन्वा गदाधर इत्यस्त्रम् रताङ्गपाणिरक्षोभ्य इति नेत्रम् त्रिसामसामगः सामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धनः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे विष्णोर्दिव्यसहस्रनाम जपे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैक्यते मौक्तिकानाम् मालाक्लुप्तासनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैः उपरि विरचितैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयनर्गणाशनर्गणाशैकपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियरसुरनीलश्चन्द्रसूर्यचनेत्रे कर्णावासा शिरोद्यैर्मुखमपि दहनो यस्य वासेयमाब्धिः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोभाषिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं सरसाचतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमामृतश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरि ओम् विश्वं विष्णुर्वषत्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगनिधानेता प्रधानपुरुषेश्वरः
नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थानुभूतादिर्निरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मलप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टो स्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्मा विश्वरेता प्रजाभव संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः विशाखपिरमे आत्मा सर्वयोग विनिसुतः वसुर्वसुमना सत्य समात्मा संमितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रु विश्वयोनिश्चुचिश्रवः अमृत शाश्वतस्थाणुवरारोहो महातपः सर्वगः सर्वविद्वानो विश्वसेनो जनार्दनः वेदो वेदविदाव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः आनगो विजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघः सुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाधृत् महेश्वासो महीवर्ता श्रीनिवासः सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिरितमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्य सर्वदृक्सिंहा सन्दाता सन्धिमान् स्थितः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्वग्वी वाचस्पतिर्दारतिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृतात्मा संवृत सम्प्रवर्तनः अहः संवत्सरो वाणी रणियो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वश्रुत् विश्वभुक् विभुः सत्कर्ता सत्कृता साधु जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृत्सिद्धिः सिद्धार्थ सिद्ध संकल्प सिद्धिदा सिद्धिसाधनः वृषाली वृषभो विष्णुर्वृषापरा वृषोदरः वर्धनो वर्धमानस्य विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिविष्टप्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशोद्भवो भानु शशबिन्दुः सुरेश्वरः औषधं जगतसेतु सर्वधर्मपराक्रमः भूतभव्यभवन्याता पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमहायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तजेत् इष्टो वसिष्ठशिष्टेष्ट सिकण्डीनरुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रजितप्राण प्राणदो वासुवानुजः अपानिधिरधिष्ठानमप्रकृतप्रतिष्ठितः
स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवो पुरन्दरः अशोकस्तारणस्तारशूरशौरिजनेश्वरः अनुकूलस्तदावर्तः पद्मी पद्मनिवेक्षणः पद्मनाभोरविन्द्राक्ष पद्मगर्भशरीरवृत् महर्षिरुद्रो वृतात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वरक्षणलक्षण्यो लक्ष्मीवासमितिञ्जयः वृक्षरोहितो मार्गो हेतुर्दामोदरश्चः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षो वनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परमस्पर्शः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिर्मतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्राणवाक्पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानु प्रमाणं बीजमव्ययम् अर्धोऽनर्धो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविश्वो भूर्धर्मभूतो महामहः नक्षत्रिनेमि नक्षत्री क्षमः क्षामः समीयनः यज्ञो यो मह्यस्यताङ्गतिः सर्वदर्शी निवृतात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुखसः सुहृत् मनोहरो जितक्रोधो वीरबाहुविदारणः स्वापनः स्वतो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुरुधर्मी सर्वक्षमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः तपस्विनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवहृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतहृद्गोप्ता कवीन्द्रो भूरिदक्षिणः सोमपो मृतकः सोमः पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारसाक्षरापतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः महोदशयोऽन्तकः अजो महास्वाभाव्योचिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षि कविराचार्य कृतज्ञो मेदिनीपतिः कृपालस्यक्षो महाशुद्धकृताकृत् महावराहो गोविन्दः शुचेन कवनाङ्गदी गुह्यो गहनो गुप्तश्चक्रगदाधरः वेदस्वाङ्गोजितः कृष्णो धृतशङ्करशनोजकः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य शैष्णोत्तरशततमः सुदन्वागण्डपरशो दानुरविनप्रदः दिविसर्वदुर्व्यासो वाचस्पतिनयो निजः त्रिसामसामगसाम निर्वाणं भेषजं विशत् संन्यासकृच्छान्तो निशान्तिपरायणम् शुभाङ्गशान्तिदर्शनकुमुदकुमलेश्रयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषाप्रियः अनिवर्ती निवृतात्मा संक्षेप्ता क्षेमकृत्स्यः श्रीवत्सवक्षः श्रीवासः श्रीपति श्रीमताम्बरः श्रीधर श्रीधर श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीधर श्रेय श्रीमान् त्वकत्रयाश्रयः स्वक्षस्वङ्गस्तदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्न सर्वसक्षरः भूषयो भूषणो भूतेर्विशोकशोकनाशनः अर्चिष्मारर्चितः कुम्भो विशुद्धात्मा विशोधनः
अनिरुद्धो प्रतिरथो नमितविक्रमः कालनेमिषावीरश्चनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवक्केशिया हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देशः पुरुषो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महारथः महाकृतो महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णपूर्णैः पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुप्रसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्यामुनः भूतवासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरो तापराजितः विश्वमूर्तिर्महामूर्तिर्तीर्थमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकः सवक्किं यत्तपनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो पराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो शताशीलसहस्रः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधृत् सुमेधा मेदनो धन्य सत्यमेधराधरः तेजो वृषो द्विधरा सर्वशस्त्रप्रधानः प्रग्रहो निग्रहो व्यग्रो नैतो शृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेदविवेकपात् सामर्थो निवृत्तात्मा दुर्जयो दुर्निर्ममः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकशारङ्ग सुतन्तु वर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्यवसुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनिशृङ्गीजयन्ति सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्द्रकर्णपावनो निलः अमृतांशोऽमृतः सर्वतोमुखः सुलभः सुरवरसिद्धशत्रुजितेर्वतावनः नैरोधुम्बुर्वरो सत्त्वाच्चानुरन्ध्रो निषूदनः सहस्रार्चिः सप्तजिह्वा सप्तैदशसप्तवाहनः अमृतेर्नभोचिन्त्यो भयदुर्भयनाशनः अनुर्भुत्कृतस्थूलोगणवृण्यरुणनामहान् अधृतस्वाधृतस्वास्वप्राप्वंशोवंशवर्धनः भारतकृतयोगी योगी शतकामलः आश्रमश्रमः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिताधमः अपराजितः सर्वसहो नियन्तो नियमो यमः सात्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोह प्रियदुर्दीवर्णनः विहाय रविलोचनः सूर्यः रविलोचनः अनन्तभूतभुक्भोक्ता सुतदो नैकदोग्रजः अनिर्विण्णः सदामर्षि लोकाधीशानमद्भुतः सनातनः कपिलव्ययः स्वस्ति न स्वस्ति कृत्स्वस्ति स्वस्ति स्वस्ति दक्षिणः औरद्रकुण्डलितग्रीविक्रम्योजितशासनः दक्षो दक्षिणक्षमिनाम्बरः विद्वत्तमो वीतभयो पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुष्कृतनाशनः वीरः रक्षणसन्तो जीवनः पर्यवसितः अनन्तरूपोऽनन्तश्रीजितमन्योरयापनः चतुरश्लोकवीरात्मा विदिशो व्याधिशो दिशः अनादिर्पूर्वो लक्ष्मी सुवीरोऽर्जुनाङ्गदः जननो जनजन्मादि भीमो भीमपराक्रमः
आधारनिलयो दाता पुष्पहासा प्रजागरः ऊर्ध्वधस्वपदाचार प्राणवक्प्रणः प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरायुधः ऊर्ध्वस्वस्तरः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यग्नि यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञकृत्यमन्नमन्नादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनश्रेष्ठ श्रीसपावनाशनः शङ्खवृद्धकी चक्री साङ्गधर्वागदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नम इति वनमाली गदीशाङ्गी शङ्की चक्री चनन्तकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री चनन्तकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्की चक्री चनन्तकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षतु So up to here, Hare Krishna, up to here is the 1000 names of Vishnu. So this is where Vishnu Dev chanted the 1000 names of Vishnu, Vishnu Sahasranam. So what we continue is the Falashruti. So what happens if we chant Vishnu Sahasranam? Sri Vishnu Vacha Itidam Kirtaniyasya Kesavasya Mahatmanah नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितं यैदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रे च मानवः वेदान्तको ब्राह्मणस्य क्षत्रियोऽविजयी भवेत् वैश्यो धनसमृद्धस्य सुखमवाप्नुयात् श्री राधा गिरधारी की जय, गौरताय की, जगन्नाथ बलदेव सुभद्रमाय की। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थीचार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थीचाप्नुयात् प्रजाः भक्तिमान्यसदोध्याय शुचिस्पद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेय प्राप्नोत्यनुत्तमम् नभयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धृतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयामुच्येत भीतस्तु मुच्येतापन्नः आपदः दुर्गान्यतिरत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधि भयं नैवोपजायते इमं स्तवमधीयानश्रद्धा भक्तिसमन्वितः युज्येतात्मा सुखशान्ति श्रीहृति स्मृतिर्दिभिः न क्रोध न मात्सर्यं न लोभ न शुभमतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्कनक्षत्रं कम्पितो भूर्महोदधिः वासुदेवस्य वीर्येण विवृतात्मा महात्मनः ससुरासुरगन्धर्वं स यक्षोराक्षसम् जगद्वसे वर्ततेन कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजोबलं धृतिः वासुदेवात्मकाम्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनमाचारः प्रधनं परिकल्पितः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः एव महाभूतानि रावतः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याचिष्पादि कर्म च वेदशास्त्राणि विज्ञान एतत् सर्वं जनार्दनात् एको विष्णुर्महाद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुक्ते विश्वभव्ययः
इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्यैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजमेवं जगतः प्रथमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नमः इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशय ॐ नमः इति। व्यास उवाच वासनाद्वासुदेवस्य वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तुते। श्रीवासुदेव नमोऽस्तुते ॐ नमः इति। पार्वती उवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैः नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने। श्रीराम नाम वरानने ॐ नमः इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षशिरोभावे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ॐ नमः इति। सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच अनन्या चिन्तयन्तो मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता शिथिलाश्चभीता घोरेषु सव्यादिषु वर्तमाना संकीर्तनारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वं श्रीकृष्णार्पणमस्तु। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे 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 राम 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 हरे